मातरं मुनिम् यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये श्रीमते रामानुजाय नमः। श्रियः कान्तो अनन्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः अभोमिर्भूमिर्यो न जनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे प्रणम्य शिरसाचार्यंस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थप्रकाश्यते। युक्ति वहाँ है, वो मंगवा लो, उसमें है चश्मा, वो इनको भेज दो और महेंद्र को फोन करना पड़ेगा तो ही मिलेगा। श्रीमद्वेदान्तदीपे तृतीये साधनाध्याये तृतीयः गुणोपसंहारपादः तत्र विंशाधिकरणं विद्यामयकृत्वनुप्रवे तत्र पूर्वविकल्पः प्रकरणात् स्यात् क्रियामानसवत् अतिदेशाच्च विद्यैव तु निर्धारणात् दर्शनाच्च श्रुत्यादिबलीयस्त्वाच्च न बाधः अनुबन्धादिभ्यः प्रज्ञान्तर पृथक्त्ववत् अदृष्टश्च तदुक्तम्। एवं न सामान्यादप्युपलब्धेः मृत्युवत् न हि लोकापत्तिः परेण च शब्दस्य ताद्विध्यं भूयस्त्वात् अनुबन्धः इति सप्तसूत्रात्मकम् इदं पूर्वविकल्पाधिकरणम्। अत्र अस्मिन् अधिकरणे पूर्वविकल्पाधिकरणे मनश्चित्तोऽग्निश्चित्तः इत्यादिना उक्तानां वाक्यानां विचारः अग्निरहस्य उक्तानां वाक्यानां विचारः क्रियते। एतेषाम् अग्निविद्यायाम् उक्तानां विद्यामयत्वमेव। यद्यपि अग्निरहस्ये अग्निविद्यायाम् उक्ताः इमे विषयाः तथापि इमे उपासनानुप्रविष्टाः एव। एतेषामपि विद्यामयत्वमेव इत्याकारकम् अर्थतत्त्वं संसाध्य प्रदर्श्यते। तत्कथमिति अग्नीनां विद्यारूपत्वं कीदृशम् इत्याकारकम् अर्थतत्त्वं वयम् अस्मिन् अधिकरणे अवगन्तुं प्रभवामः। तदादौ अस्य अधिकरणस्य पारायणम्। मदीयम् उपनेत्रं न दृश्यते, अतः भवानेव पारायणं कर्तुं शक्नोति वा पश्यतु। पूर्वविकल्पः प्रकरणात् स्यात् क्रियामानसवत् वाचसनेयके अग्निरहस्ये मनश्चित्तो वाक्चित्तः प्राणचितश्चक्षुश्चितः इत्यादिना मनश्चित्तादयः अग्नयो मनश्चित्तादयः अग्नयो विद्यारूपाः श्रूयन्ते। किमेते क्रियामयकृत्वभूताः उत विद्यामयकृत्वङ्गभूताः इति संशयः। अस्मिन् प्रकरणे
विद्यामयक्रत्वनुबन्धिग्रहस्तोत्रादिदर्शनेऽपि क्रतोः विधानाभावात् फलान्तर अप्रतीतेश्च पूर्वत्र असद्वा इदमग्र आसीत् इत्यादिना इष्टकचितस्याग्नेः प्रकृतत्वात् मनश्चिदादयः च एतेषां मनश्चितादिषु च मनश्चितादिषु च तेषाम् एकैक एव तावान् यावान् असौ पूर्वः इति तत्कार्यातिदेशात् इष्टकचितेनेषां विकल्पप्रतीतेश्च इष्टकचिदाग्निशेषभूत क्रियामयक्रत्वनुप्रवेशेन तदङ्गभूताः इति पूर्वः पक्षः राद्धान्तस्तो ते हैते विद्याचित एव विद्यया हि एवैत एवं विदिश्चिता भवन्ति इति मनश्चिदादीनां संपादिकाग्नित्वेन विद्यारूपत्वे सिद्धेऽपि ते हैते विद्याचित एव इति श्रुतिविद्यामयक्रत्वं गत्वेन येषां विद्यारूपात् अवगत्यार्थेति निश्चयात् सन्निहितेः मानसैः ग्रहस्तोत्रादिभिः क्रत्वनुबन्धैः अनुवादवाक्यसरूपवाक्यप्रतिपादितैः क्रतुदर्शने सति वचनानि तु अपूर्वत्वात् इति न्यायेन मनश्चिदादीनां शेषीभूतविद्यामयक्रतोः विधिः परिकल्प्यते येषाम् एकैक एव तावान् यावान् असौ पूर्वः इति अतिदेशेन इष्टकचिताग्नेः स्वशेषीभूतक्रतुद्वारेण यत्फलं तदैव येषां स्वशेषीभूतविद्यामयक्रतुद्वारेण फलम् इति निश्चीयते इति विद्यामयक्रत्वङ्गभूता एव मनश्चिदादयः सूत्रार्थस्तु मनश्चितादिः क्रिया स्यात् क्रियामयक्रत्वङ्गभूत इत्यर्थः कुतः प्रकरणात् पूर्वप्रकृतेन इष्टकचितेन अव्यभिचरित क्रतुसम्बन्धिना उपस्थितगृहीतत्वेन तदङ्गभूतानां येषाच्च अग्नित्वेषाञ्च अग्नित्वात् तेन इष्टकचितेन विकल्पः विद्यारूपाणामपि येषां क्रियामयक्रत्वङ्गभावः न विरुध्यते द्वादशाङ्गभूतमानसग्रहवत् अतिदेशाच्च तेषाम् एकैक एव तावान् यावान् असौ पूर्वः इति तेषु पूर्वैष्टकचितकार्यातिदेशाच्च तेन विकल्पः प्रतीयते तेन विकल्पो हि तच्छेषीभूतक्रत्वं गत्वेन विना येषां नोपपद्यते अतश्च तदङ्गभूताः विद्यैव तु निर्धारणात् दर्शनाच्च तु शब्दः पक्षं व्यावर्तयति मनश्चिदादिः विद्यैव विद्यामयक्रत्वङ्गभूत एव इत्यर्थः कुतः निर्धारणात् तेषां विद्यारूपत्वे सिद्धेऽपि ते हैते विद्याचित एव इति निर्धारणं विद्यामयक्रत्वङ्गतया येषां विद्यामयत्वख्यापनार्थम् अत्रैव विद्यामयक्रतुदर्शनाच्च तदङ्गत्वमेव येषां दृश्यते च विद्यामयक्रतुः मानसेषु ग्रहा गृह्यन्ते मनसा स्तुवन्ति मनसा शंसन्ति इत्यादौ अत्र विद्यामयक्रतौ विधिपदाश्रवणात् तत्फलसम्बन्धप्रतीतेश्च प्रकरणेन अग्न्युपस्थापित क्रत्वङ्गाताप्रतीतेश्च विद्यामयक्रत्वन्वयो बाध्यते इत्याशङ्क्याः श्रुत्यादिबलीयस्त्वाच्च न बाधः श्रुत्यादेः प्रकरणात् बलीयस्त्वेन श्रुत्याद्यवगतस्य विद्यामयक्रत्वन्वयस्य प्रकरणेन न बाधः श्रुतिस्तावत्
ते हैते विद्याचित एव इति तां विवृणोति विद्यया हे एवैता एवं विदश्चिता भवन्ति इति लिङ्गवाक्ये च भाष्ये दर्शिते। एवं विदः मनश्चक्षुरादिव्यापारेषु अग्नित्वं सम्पादयितुः एते मनश्चिदादयः विद्यायुज्यया प्रधानभूतया चिता भवन्ति इत्यर्थः। मानसेषु गृह्यन्ते इत्यादौ विधिपदाश्रवणात् विद्यामयक्रतुविधिः न सम्भवति। तदसम्भवादेव तदन्वयोऽपि न सम्भवति इत्याशङ्क्याः। अनुबन्धादिभ्यः प्रज्ञान्तरपृथक्त्वावत् अदृष्टश्च तदुक्तम्। गृहस्थोत्रशास्त्रेभ्यः गृहस्थोत्रशस्त्रेभ्यः यज्ञानुबन्धेश्च यज्ञानुबन्धेभ्यः इष्टकचितान्वयिनः क्रतोः अत्र विधीयमानविद्यामयक्रतुपृथक्त्वम् अवगम्यते। प्रज्ञान्तरपृथक्त्ववत् यथा प्रज्ञान्तराणां दहरविद्यादीनां पृथक्त्वहेतुभ्यः पृथक्त्वम् आदिशब्दात् पूर्वोक्तश्रुत्यादिः गृह्यते। श्रुत्यादिना अनुबन्धैश्च विद्यामयक्रतुविधिः परिकल्प्यते इत्यर्थः। दृष्टश्च अनुवादसरोपेऽपि कल्प्यमानः विधिः यदेव विद्यया करोति इत्यादौ तदुक्तम्। वचनानि तत्पूर्वत्वात् इति यत्तु उक्तम् अतिदेशाच्च इष्टकचितशेषीभूतकृत्वन्वयो गम्यते इति तत्राह न सामान्यात् उपलब्धेः मृत्युवत् न हि लोकापत्तिः। न अवश्यम् अतिदेशेन इष्टकचिताग्नितुल्यदेशत्वमपि आश्रयणीयम् येन सामान्येन अतिदेशोपलब्धेः। स एष एव मृत्युर्य एष एतस्मिन् मण्डले पुरुषः इतिवत् फलसामान्येन भविष्यति अतिदेशः। न हि तत्र मण्डलपुरुषे मृत्युलोकापत्तिरपि अतिदृश्यते। अपितु मृत्युवत् सर्वसंहृतृत्वमेव। परेण च शब्दस्य तद्विध्यं भूयस्त्वात्तनुबन्धः। परेण च ब्राह्मणेन अस्य मनश्चिदाद्यभिधायिनः शब्दस्य तद्विध्यं तद्विधत्वं विद्यामयप्रतिपादकत्वम् अवगम्यते। परेण हि ब्राह्मणेन अयं वावलोक एषो अग्निचितस्तस्याप एव इत्यादिना पृथक् फला विद्यैव विधीयते। न अग्निरहस्ये क्रियामया एव विधीयन्ते इति नास्ति नियम इत्यर्थः। क्रियाप्रकरणे तु येषां मनश्चिदादीनाम् अनुबन्धः सम्पादनीयानाम् अग्न्यङ्गानां भूयस्त्वात् क्रियते। अतः विद्यामयकृत्वङ्गभूता एव मनश्चिदादयः अग्नयः इति पूर्वविकल्पाधिकरणम्। श्रीमते रामानुजाय नमः। वो लेके आया क्या देखो? हाँ? बाहर देखो आया हो क्या? पूर्व विकल्पः स्यात् क्रियामानसवत्। अत्र मनश्चितादयः अग्नयः अग्निरहस्ये उपदिश्यन्ते। मनश्चितो वाक्चितः प्राणचितश्चक्षुश्चितः इति। कौन वे?
तत्र एते अग्नयः मनश्चिदग्निः वाक्चिदग्निः प्राणचिदग्निः चक्षुश्चिदग्निः एतत् वाजसनेयसंहितायाम् अग्निरहस्य भागे उपदिश्यते। अग्निरहस्ये उपदिश्यमानाः इमे मनश्चितादयो अग्नयः किं विद्यारूपाः उत क्रियारूपाः इति संशयः। अग्निः अग्निकार्यम् इत्येवं रूपेण आयाति चेत् तत्र क्रियामयत्वमेव खलु। अतः क्रियामयत्वम् एतेषाम् इत्येवं रूपेण तत्र भाति। अतः एतेषां यद्यपि तत्र मनसा चीयमानः अग्निः चीयमानः इति चेत् तत्र उपास्यमानः अथवा उद्दीप्यमानः इत्यर्थः। मनसा चीयते, वाचा चीयते, प्राणेन चीयते, चक्षुषा चीयते। अतः वाक् चक्षुः मनः प्राणः इत्येवं रूपेण उपपादनात् प्राणचिदग्निः मनश्चिदग्निः इत्येवं रूपेण अग्निस्वरूपमेव अत्र प्रोक्तम्। अतः एतेषां विद्यारूपत्वम् उत क्रियारूपत्वम् इत्येवं रूपेण तत्र सन्देहस्य कृते अवकाशो भवति। तदानीं यदि विद्यामयत्वं तर्हि विद्यामयकृत्वङ्गत्वं, विद्यामयक्रतुः इति चेत् उपासनम्, क्रियामयत्वं चेत् तदानीं क्रियामयक्रत्वङ्गत्वं नाम क्रियामयक्रतुः इति चेत् यज्ञयागादिरूपेण आहुतिप्रदानादिरूपेण विद्यमान क्रियामयक्रतुः, क्रियामय उपासनम् इत्यर्थः। तत् कर्म इत्यर्थः। नाम विद्याङ्गत्वम् एतेषाम् उत कर्माङ्गत्वम् इति प्रश्नः। किमेतेः क्रियामयकृत्वङ्गभूताः उत विद्यामयकृत्वङ्गभूताः इति संशयः। क्रियामयकृत्वङ्गभूताः एव इति पूर्वः पक्षः, विद्यामयकृत्वङ्गभूतः एव इति सिद्धान्तः। क्रियामयकृत्वङ्गभूतत्वम् उपपादयतां पूर्वपक्षिणाम् अभिप्रायः अयम् यद् अस्मिन् प्रकरणे विद्यामयकृत्वनुबन्धिग्रहः स्तोत्रादिदर्शनेऽपि क्रतोर्विधानाभावात् फलान्तर अप्रतीतेश्च पूर्वत्र असद्वा इदमग्र आसीदित्यादिना इष्टकचितस्य अग्नेः प्रकृतत्वात् मनश्चितादिषु च तेषामेकैक एव तावान् यावानसौ पूर्वः इति तत्कार्य अतिदेशात् इष्टकचितेन येषां विकल्पप्रतीतेश्च इष्टकचिदग्निभूत क्रियामयकृत्वनुप्रवेशेन तदङ्गभूताः इति प्रबलः पूर्वपक्षः। प्रकरणमिदं इष्टकचिदग्निप्रकरणम्। अत्र अग्नीनां मध्ये एकः अग्निः इष्टकचिदग्निः। इच्छापूर्वकम् उद्दीप्य समुत्पादित अग्निविशेषः तदग्निः।
इदानीं सः तत्र इष्टकचिदग्निप्रकरणविशेषः प्रकृतः तत्रैव एतेषामपि उपपादनं मनश्चितादीनां यद्यपि अस्मिन् प्रकरणे स्तोत्रादिकं दृश्यते स्तोत्रं नाम स्तुतिः कस्य स्तुतिः चेत् विद्यामयकृत्वङ्गस्तुतिः विद्यामयकृत्वङ्गत्वेन रूपेण स्तोत्रं शस्त्रम् इत्यादिकं दृश्यते तत्र स्तुत्यादिकं यद्यपि दृश्यते विद्यामयकृत्वङ्गत्वेन रूपेण तथापि उपासनं तु न विधीयते अत्र क्रतोः विधानाभावात् अत्र क्रतुशब्दः उपासनपर्यायः क्रतोः विधानाभावात् नाम विद्यामयक्रतोः विधानाभावात् कान्तर अप्रतीतेश्च अन्यत् फलं किमपि अत्र नोपपादितम् कस्य कृते मनश्चितादीनां कृते मनश्चितादीनां कृते अन्यत् किमपि फलं न उपपादितम् इष्टकचितः यत् फलं तदेव अस्यापि फलम् इष्टकचित्तु अग्निरूपं तत् अतः स्पष्टयन्ति तत्र असद्वा इदमग्र आसीत् इति आरम्भः इदम् अग्रे असद्रूपेण आसीत् असत्स्वरूपेण आसीत् अविद्यमानस्वरूपेण आसीत् इदम् इत्थम् एतादृशम् इति वक्तुं न शक्यं तत्तादृशस्वरूपेण आसीत् वाचामगोचरत्वेन रूपेण आसीत् इत्यर्थः नाम असत्कल्पमासीत् नाम नामरूप विभाग अनर्हमासीत् इत्यर्थः तत्र असद्वा इदमग्र आसीत् इत्यारभ्य इष्टकचिदग्नेः एव प्रकरणं भवति तत् आरम्भो भवति अतः स्पष्टयन्ति इष्टकचितस्य अग्नेः प्रकृतत्वात् एवं मनश्चितादिषु तेषामेकैक एव तावान् यावानसौ तावान् असौ असौ इति चेत् इष्टकचिताग्निः इष्टकचिदाग्निः यावान् वर्तते तावानेव तेषाम् एकैकः अपि विद्यते मनश्चितादिषु एकैकः अपि तावानेव यावान् असौ इष्टकचिदाग्निः यावान् वर्तते तावानेव मनश्चितादीनाम् अपि इत्युपपादयति नाम इष्टकचिदग्नि समानत्वं मनश्चिदादि अग्नीनाम् उपपाद्यते मनश्चितः प्राणचित् एवं रूपेण तत्र वाक्चित् एवञ्च चक्षुश्चित् इत्येवं रूपेण उच्यमानानाम् एतेषामपि तावानेव यावान् असौ नाम अग्निचिदाग्निः अस्ति खलु इष्टकचिदाग्निः अस्ति खलु तावान् तावत् तत्समानः इत्यर्थः इति नाम इष्टकचिदाग्नौ यावान् अर्हः वर्तते कार्यप्रकल्पः वर्तते तावानेव कार्यप्रकल्पः तत्रापि नाम इष्टकचिद मनश्चितादिष्वपि एवञ्च तद्वत् एतत् इति चेत् इष्टकचित् यद्वर्तते तत्
कार्यरूपेण विद्यमानं विद्यामयं नास्ति कार्यमयं तत् क्रियामयं तत् अतः यथा इष्टगतिते क्रियामयं तथा मनश्चितादिकमपि क्रियामयम् इत्यर्थः इष्टगचितेन येषां विकल्पप्रतीतेश्च यावानेव एतेषाम् इति चेत् तावान् असौ इति चेत् तदानीं यथा इष्टगचित् तथैव मनश्चितादिकमपि इत्यर्थः नाम तत्समानता एतेषां तदानीम् इष्टकचिद्वा कर्तुं शक्नोति मनश्चिद्वा अनुष्ठातुं शक्नोति प्राणचिद्वा अनुष्ठातुं शक्नोति तद्विना चक्षुश्चिद्वा अनुष्ठातुं शक्नोति नाम इष्टकचितेन सह एतेषामपि मनश्चित् वाक्चित् चक्षुश्चित् प्राणश्चित् इत्येतेषामपि चतुर्णां विकल्पः एव इति ज्ञायते अथवा एते वा इत्यर्थः एतेषां मध्ये अन्यतमो वा इत्यर्थः तत्समानत्वात् विकल्पः एव अतः विकल्पप्रतीतेः इष्टकचिदग्नि शेषभूतक्रियामयकृत्वानुप्रवेशः इष्टकचिदग्नौ यथा क्रियामयत्वं तद्वदेव एतस्मिन्नपि एतेष्वपि मनश्चित् प्राणचित् चक्षुश्चित् वाक्चित् इत्येतेष्वपि क्रियामयकृत्वङ्गत्वमेव कृत्वप्रवेशः एव नाम क्रियामयकृत्वप्रवेशत्वम् अथवा अतः क्रियामयकृत्वङ्गत्वमेव एतेषामपि यथा मनश्चित् यथा इष्टगतिदाग्नेः क्रियामयकृत्वङ्गत्वं तथैव मनश्चितादीनामपि क्रियामयकृत्वङ्गत्वमेव तदङ्गभूतत्वमेव इत्यर्थः अतः मनश्चितादयः अपि क्रियामयकृत्वङ्गभूताः एव न तु विद्यामयकृत्वङ्गभूताः उपासनाङ्गभूताः न ज्ञानरूप उपासनाङ्गभूताः न प्रत्युत क्रियारूप उपासनाङ्गभूताः इत्यर्थः इति प्रबले पूर्वपक्षे प्राप्ते उच्यते राद्धान्तस्तु तत्र वाक्यं वर्तते अतः विद्यामयकृत्वङ्गत्वमेव एतेषां कथमिति दर्शयति ते हैते विद्याचित एव विद्यया हैवैत एवं विदिश्चिता भवन्ति ते हैते ते के ते मनश्चितादयः हि यतः एते विद्याचितः एव क्रियाचितः न विद्याचितः एव विद्यामयत्वमेव एतेषां विद्यया उद्दीप्यमानत्वमेव क्रियया उद्दीप्यमानत्वं नास्ति वयं लोकेपि यज्ञयागादिकमपि आलोकयामः उपासनमपि आलोकयामः उपासनादिकं सर्वमपि विद्यया उद्दीपिताः भवन्ति एवञ्च तत्र अनुष्ठानादिकं सर्वं क्रतुरूपेण विद्यमानं यज्ञयागादिरूपेण विद्यमानं क्रियया एव उद्दीपिताः भवन्ति यथा मन्दिरादिषु कैङ्कर्यादिकं क्रियया उद्दीपिताः भवन्ति कथा प्रवचनादिकं सत्सङ्गादिकं भगवदनुसन्धानादिकं विद्यया उद्दीपिताः भवन्ति अतः विद्याचित्तम् एवं क्रियाचित्तम् एतद् उभयमपि अस्माभिः अवगन्तव्यं विद्याचित्तम् इति चेत् विद्यामयत्वम् इत्यर्थः क्रियाचित्तम् इति चेत् क्रियामयत्वम् इत्यर्थः अतः
स्पष्टयति विद्यया हैवैते एवं विधि चिता भवन्ति एवं विधिः चिता भवन्ति विद्यया ये उद्दीपिताः भवन्ति तेष्वेव एते चिताः भवन्ति मनश्चितादयः उद्दीपिताः भवन्ति प्रकाशिताः भवन्ति इत्यर्थः अतः एतेषां क्रियामयकृत्वं गत्वं न अपि तु विद्यामयकृत्वं गत्वमेव कुतः साक्षात् श्रुतेः विद्यमानत्वात् इत्यर्थः यद्यपि पूर्वपक्षे पूर्वविकल्पमेव वक्ति नाम क्रियामयकृत्वं गत्वमेव वक्ति कुतः क्रिया एव तत्र स्यात् प्रकरणे एवं रूपेण विद्यमानत्वात् अतः मनश्चितादीनां संपादिक अग्नित्वेपि विद्यारूपत्वे सिद्धेपि मनश्चित् इत्येवं रूपेण वर्तते तत् संपादिक अग्नित्वेन विद्यारूपत्वे सिद्धेपि एतेषां विद्यारूपत्वमेव उदा मनश्चित् प्राणचित् इत्येवं रूपेण उच्यते तेन उद्दीपितः इति चेत् सः अग्निः विद्यामय अग्निः एव क्रियामय अग्निः न भवति कुतः इति चेत् तत् स्पष्टयति ते हैते विद्याचित एव श्रुतिप्रबलरूपेण ते एते मनश्चितादयः विद्याचित एव इति अवधारणपूर्वक उपपादनम् इति श्रुतिः विद्यामयकृत्वङ्गत्वेनैव एतेषां विद्यारूपतां केषां मनश्चितादीनां मनश्चित् वाक्चित् प्राणचित् इत्येतेषाम् अवगत्यर्थता इति निश्चयात् विद्यारूपताम् अवगत्यर्थता इति निश्चयात् विद्यारूपत्वम् अवगत्यैव एतेषाम् अर्थनिश्चयः शक्यः यदि विद्यामयत्वं नाङ्गीक्रियते तर्हि चक्षुश्चित् प्राणचित् एतेषां यत् क्रियामयकृत्वं गत्वं कथमपि वक्तुं न शक्यते सन्निहितैः मानसैः ग्रहस्तोत्रादिभिः कृत्वनुबन्धैः अनुवादवाक्यस्वरूपवाक्यप्रतिपादितैः क्रतुदर्शने सति वचनानित्वपूर्वत्वात् इति न्यायेन मनश्चितादीनां शेषीभूतविद्यामयक्रतोः विधिः परिकल्प्यते सन्निहितैः मानसैः ग्रहस्तोत्रादिभिः यद्यपि क्रियामयक्रतौ यत् स्तोत्रं भवति शस्त्रं भवति यत् ग्रहः भवति ग्रहः नाम पात्रविशेषः स्तोत्रं भवति एवञ्च शस्त्रं भवति शस्त्रवाक्यम् इत्येवं रूपेण क्रतौ क्रियामय क्रतौ उच्यमानं तत् यद्यपि मनश्चित् प्राणचित् इत्यादिष्वपि ग्रहः स्तोत्रम् इत्यादिकमस्ति शस्त्रम् इत्येतदपि अस्ति अनेन क्रियामयत्वमेव इत्येवं रूपेण दृश्यते अतः अनुवादवाक्य स्वरूपवाक्य प्रतिपादकैः अनुवादवाक्यादिकं यद् भवति श्रुतौ क्रियामयक्रतु निरूपणवेलायां
तत्स्वरूपवाक्यं तत्र उच्यते क्रतुदर्शनमेव भवति। क्रतुः नाम होमः क्रिया। तथापि वचनानि तु पूर्वत्वात् इति पूर्वमीमांसा सूत्रम्। वचनानि एवं रूपेण भवेत्, परन्तु तत्सर्वमपि पूर्वानुवृत्तमेव भवति। पूर्वं यदुपपादितं तदनुसृत्यैव भवति इत्यर्थः। नाम पूर्वं तु मनश्चिता विद्यारूपक्रतुः प्रोक्ता, अतः विद्यामयक्रतोः एव एतेषां वाक्यानां विधिरूपत्वम् अङ्गीक्रियते। नाम विद्यामयकृत्वमेव उच्यते। मध्ये कदाचित् क्रियामयक्रतोः अङ्गरूपेण विद्यमान वाक्यादिकं श्रुतिवाक्यं तत् ग्रहः स्तोत्रम् इत्यादिकम् आगतम्। अतः क्रियामयकृत्वमेव इत्येवं रूपेण भाति, क्रियामयत्वमेव इति भाति। तथापि तत्पूर्वं विद्यामयक्रतुः एव प्रोक्ता, तस्यैव अत्र अनुवादः, तत्सम्बन्धी एव उपपादनम्। अतः क्रियामयक्रतोः उपपादनात् प्रागेव यदुपपादितं विद्यामयक्रतुः तस्यैव अत्र स्वीकारात् तदङ्गत्वेन रूपेणैव एतत् उपपादनादिकं कर्तव्यम्। एवञ्च ग्रहस्तोत्रशस्त्रादिकमपि एतस्मिन् प्रकरणे पठितं निखिलमपि विद्यामयकृत्वङ्गे एव भवति, न तु क्रियामयकृत्वङ्गत्वेन रूपेण भवति इत्यभिप्रायः। अतः दर्शयति मनश्चितादीनां शेषीभूत विद्यामयक्रतोः एव विधिः इति परिकल्प्यते इति निश्चीयते, चिन्त्यते। यतोहि तत्र स्पष्टरूपेण उपपादनं करोति। ते हैते विद्याचित एव इत्युक्त्वा एवं विधिचिताः भवन्ति इत्यपि उपपाद्य ततोः पूर्वं तेषामेवैकैकः एव यावानसौ पूर्वः। पूर्वमेव एतद् वाक्यमपि उद्धृतमासीत्। तेषाम् एकैक एव तावान् यावानसौ पूर्वः। तेषाम् एकैकः अपि तत्र अग्निचिदासीत् खलु, तत्सदृशमेव इदं सर्वमपि मनश्चितादिकमपि इत्येवं रूपेण उपपादयति चेत् यद्यपि मनसि भाति अग्निचित् सदृशमेव इदं सर्वमपि इति, अग्निचित् सदृशमेव इदं सर्वमिति चेत् अग्निचित् क्रियामयम्, अतः तद्वत् एतत् सर्वम् इति चेत् एतेषामपि क्रियामयत्वमेव इत्येवं रूपेण तद्वाक्यस्य आलोकनेन भाति। परन्तु अतिदेशेन इष्टकचिताग्नेः स्वशेषीभूतक्रतुद्वारेण यत्फलं, नाम तत्र इष्टकचिदग्नेः यत्फलं तदेव फलम् एतेषामपि। इष्टकचिदग्नेः यत्फलं तदेव फलम् एतेषामपि मनश्चितादीनां। नाम इष्टकचित् कृते एतत् सर्वमपि अङ्गभूतमेव इत्यर्थः। स्वशेषीभूतक्रतुद्वारेण यत्फलं तदेव येषां स्वशेषीभूतविद्यामयक्रतुद्वारेण फलम् इति निश्चीयते। विद्यामयक्रतुद्वारेणापि तेषां यत्फलं तदेव एतेषामपि फलं, तस्य यत्फलं तदेव इष्टकचिदाग्नेः यत्फलं तदेव एतस्यापि फलम्। अतः इष्टकचिदाग्निः तस्य अङ्गरूपेण एतदुच्यते इति चेत् एतेषां विद्यामयत्वनिश्चयात् एतेषामपि विद्यामयकृत्वङ्गभूतत्वमेव।
विद्यामयकृत्वङ्गभूताः एव इमे नव मनश्चितादयः। अतः तदेव अत्र स्पष्टयति सूत्रे पूर्वविकल्पः प्रकरणात् स्यात्, प्रकरणस्य आधारेण स्यात्। अतः तत्र उपपादनम् उक्तं किमिति क्रियामयकृत्वङ्गत्वम् इत्येवं रूपेण। अतः पूर्वपक्षसूत्रमिदं सूत्रार्थस्तु मनश्चितादिः क्रिया स्यात् क्रियामयकृत्वङ्गभूतः एव इत्यर्थः। कुतः? प्रकरणात् क्रियामयकृत्वङ्गप्रकरणे प्रतिपादनात् क्रियामयकृतुः का इष्टगतिदाग्निः। अतः तदङ्गभूत तत्प्रकरणे उक्तं चेत् तदङ्गमेव भवति मनश्चितादिकं। पूर्वप्रकृतेन इष्टगचितेन अव्यभिचरितक्रतुसम्बन्धिना इष्टगचित अग्निः क्रतुः तत्सम्बन्धिरूपेणैव उच्यते मनश्चितादिकम्। अतः उपस्थितक्रतुगृहीतत्वेन उपस्थितक्रतुः कः? इष्टगचिताग्निक्रतुः। तदुपजीव्यत्वेन तदु अनुगृहीतत्वेन तदङ्गभूतानाम् येषां नाम इष्टगचिताग्नि अङ्गभूतानाम् येषां मनश्चितादीनाम् अग्नित्वमेव। अतः इष्टगचितेन विकल्पः इष्टगचित एवञ्च मनश्चितादयः। इष्टगचिताग्नि उपासनं वा कर्तुं शक्नोति, मनश्चिदुपासनं प्राणचिदुपासनम् इत्येतत् वा कर्तुं शक्नोति। अतः मनश्चितादिना सह इष्टगचितः विकल्पः एव भवति इति विद्यामयरूपाणामपि येषां क्रियामयकृत्वङ्गभावः। विद्यामयकृतुः यद्यपि मनश्चित् प्राणचित् इत्येवं रूपेण उच्यमानं तथापि क्रियामयकृत्वङ्गे एव प्रकरणे पठितत्वात् क्रियामयकृत्वङ्गत्वमेव एतेषामपि तदङ्गभूतानां येषाञ्च अग्नित्वात् तेन इष्टगचितेन विकल्पः। अतः क्रियामयकृत्वङ्गभावः एव। अतः तत् न विरुध्यते इति पूर्वः पक्षः। कथं इति चेत् द्वादशाहाङ्गभूत मानसग्रहवत् द्वादशाः नाम एकादश द्वादश दिनावधि क्रियमाणं सत्रं नाम यागः द्वादशाहाङ्गयागः। तस्य तत्र मानसग्रहः इत्येवं रूपेण भवति। मनसा ग्रहचिन्तनं पात्रचिन्तनं। ग्रहो नाम पात्रं। मनसा ग्रहः चेत् मानसिकं पात्रं। मानसपात्रचिन्तनं यद्यपि पात्रम् इत्यायाति चेत् तत् क्रियामयकृतौ एव भवति, तथापि तस्य उपपादनं द्वादशाहाङ्गत्वेन रूपेण उच्यते। अतः द्वादशा मानसा ग्रहः यद्यपि मनसा विकल्पितो ग्रहः तथापि तस्य द्वादशाहाङ्गक्रतुप्रकरणे पठितत्वात् कृत्वङ्गत्वमेव नाम क्रियामयकृत्वङ्गत्वमेव। यद्यपि मानसग्रहः तथापि क्रियामयकृत्वङ्गत्वमेव उच्यते। यथा मनसा कल्पितस्यापि क्रियामयकृत्वङ्गत्वम् उच्यते प्रकरणात्, तद्वत् अत्रापि एतेषां मनश्चितादीनां मनसा कल्पितम् इत्येवं रूपेण वर्तते। अतः विद्यामयत्वमेव इति भाति चेदपि एतत् प्रकरणपठितत्वात् इष्टगचिताग्निप्रकरणपठितत्वात् इष्टगचिताग्निः क्रियामयाग्निः तत्प्रकरणे पठितत्वात् एतेषामपि मनश्चितादीनां क्रियामयकृत्वङ्गत्वमेव विद्यामयकृतरूपत्वं नास्ति इति प्रबले पूर्वपक्षे प्राप्ते इत्यर्थः। तावदेव अतिदेशाच्च
इति इदमपि पुनः पूर्वपक्षसूत्रमेव अतिदेशस्यापि तत्र दर्शनात् किमिति तेषामेवैकैकः एव तावान् यावानसौ स्पष्टवाक्यमिदम् असौ यावान् तावान् तेषामपि कः असौ अग्निः कः अग्निः इष्टकचिदाग्निः इष्टकचिदाग्निः यद्वर्तते यद् पूर्वम् इति तेषु पूर्वेष्टकचितकार्यातिदेशाच्च पूर्वप्रतिपादित इष्टकचित् कार्यं यद्वर्तते तत्प्रकरणे पठितत्वादित्यर्थः अतः विकल्पः तेन विकल्पो हि तच्छेषीभूतकृत्वङ्गत्वेन विना येषां नोपपद्यते विकल्पः इत्येवं रूपच्यते तदानीं एतेषामपि इष्टकचिदाग्निवदेव इत्यर्थः इष्टकचिदाग्निः अग्निमयः एव क्रियामयः एव अतः एतेपि मनश्चितादयः क्रियामयः एव अतः क्रियामयकृत्वङ्गत्वमेव एतेषामपि मनश्चितादीनाम् इत्येवं रूपेण स्फुटं भवति अतः तच्छेषीभूतकृत्वङ्गत्वेन विना येषां नोपपद्यते किं नोपपद्यते एतेषाम् अङ्गत्वमेव नोपपद्यते अतः एतेषाम् अङ्गत्वम् अभ्युपकार्यमेव इत्यर्थः एवं प्राप्ते उच्यते विद्यैव तु मनश्चितादयः अपि विद्यैव कार्यभूताः न क्रियामयकृत्वङ्गभूताः न अपि तु विद्यामयकृत्वङ्गभूताः एव मनश्चितादयः विद्यैव तु विद्यामयत्वमेव एतेषां क्रियामयत्वं न कुतः निर्धारणात् क्रियामयत्वमेव एतेषां विद्यामयत्वमेव एतेषाम् इति निर्धारणात् निर्धारणपुरस्सरम् इदमित्थत्वेन रूपेण उपपादनात् इत्यर्थः कथं विद्यामयत्वम् उच्यते तत्र निर्धारणं वर्तते तत्र प्रमाणं वर्तते मनश्चितादिः विद्यैव विद्यामयकृत्वङ्गभूतः एव कुतः निर्धारणात् ते हैते विद्याचित एव इति निर्धारणम् विद्याचितत्वेन रूपेणैव श्रुतौ एव निर्णयादित्यर्थः तेषां विद्यारूपत्वे सिद्धे पश्यन्तु मनश्चित् प्राणचित् वाक्चित् एवञ्च अन्यत् किमस्ति चत्वारि खलु मनश्चित् प्राणचित् वाक्चित् चक्षुश्चित् मनसा चीयते वाचा चीयते चक्षुषा चीयते प्राणेन चीयते उद्दीप्यते तत् मानसमेव उपकल्पितमेव भवति चिन्तितमेव भवति मनसा विद्यया ज्ञानेन उद्दीपितमेव उपकल्पितमेव चिन्तितमेव अनुसन्धानरूपमेव एतेषां इष्टकचिदग्निः तु अग्निरूपं तत् अग्निरूपत्वात् तत् भौतिकरूपेण उद्दीप्यमानं भवति क्रियामयं तत् एतत् विद्यामयमेव विद्यामयत्वं यद्यपि दृश्यते चेदपि इष्टकचिदग्नि प्रकरणे पठितत्वात् तदङ्गभूतत्वम् इत्येवं रूपेण आक्षेपः आसीत्
परन्तु अस्मिन् प्रकरणे यस्मिन् प्रकरणे इष्टकचिदाग्नि प्रकरणे एव एतेषाम् उपपादनं वर्तते एतेषां पृथक् फल उपपादनमपि नास्ति तेषां कृते विकल्परूपमेव इत्येवं रूपेणापि भाति तथापि एतेषां प्राणचित् चक्षुश्चित् मनश्चित् इत्येतेषां विद्यामयत्वमेव क्रियामयत्वं नास्ति एते इमे क्रिया विद्यामय एव इति निर्धार्य उपपादयति विद्यामय एव इति चेत् एवकारः अन्यं व्यावर्तयति क्रतुमयत्वं क्रियामयत्वं न इति निर्धार्य उपपादयति अवधारणपुरस्सरम् यथा तादृशस्य अवधारणस्य नैरर्थक्यं स्यात् निरर्थकता स्यात् श्रुतिः एकमपि पदम् अक्षरं व्यर्थं न व्यवहरति तथा ते हैते विद्याचित एव इति निर्धारणं विद्यामयकृत्वङ्गतयैव येषां विद्यामयकृत्वङ्गत्वेन रूपेणैव येषां ख्यापनार्थं विद्यामयत्वं ख्यापनार्थं न तु क्रियामयत्वम् अत्रैव विद्यामयक्रतुदर्शनाच्च तदङ्गत्वमेव येषाम् अत्रैव विद्यामयक्रतुदर्शनात् नाम मनसा अनुसन्धानरूपक्रतुः एव उपासनमेव उच्यते ज्ञानरूपमेव इदम् उपासनं क्रियामयरूप उपासनं नास्ति पूर्वकाण्डे सर्वत्र यज्ञयागादि उपपादनात् तत्सर्वं क्रियामयमिति कृत्वा क्रियामयक्रतुः उपासनं तत् अत्र तु उत्तरकाण्डे क्रियामयक्रतुः न अपि तु ज्ञानमयक्रतुः विद्यामयक्रतुः अतः तदङ्गत्वमेव एतेषाम् उच्यते च विद्यामयक्रतुः विद्यामयक्रतुः इति स्पष्टं दृश्यते कथं पश्यन्तु मानसेषु ग्रहाः गृह्यन्ते मानसेषु ग्रहाः गृह्यन्ते ग्रहाः पात्राणि पात्राणि गृह्यन्ते कीदृशपात्राणि मानसपात्राणि मनसा उपकल्पितेष्वेव पात्रेषु पात्राणां ग्रहणम् स्तुतिरपि मानसस्तुतिः क्रियामयस्तुतिः न क्रियामयस्तुतिः इति चेत् तदानीं यज्ञशालायां सः शस्त्रं स्तुतिञ्च करोति खलु अग्निध्रः अग्निं यः धरते अग्निरक्षकरूपेण वितिष्ठते सः शस्त्रप्रयोगं करोति स्तुतिप्रयोगं करोति तत्र उच्चैः सह प्रणवनादपुरस्सरं तत्र उपपादनं करोति तत्सर्वं तु क्रियामयम् विद्यामयत्वं न क्रियामयत्वमेव अस्ति परन्तु अत्र पात्राणां ग्रहणमपि मानसङ्ग्रहणम् मनसा स्तुवन्ति मनसा शंसन्ति स्तुतिरपि मनसा शंसनं कथनमपि मानसिकमेव अतः विद्यामयत्वमेव कृतमयत्वं नास्ति क्रियामयत्वं नास्ति अत्र विद्यामयक्रतौ विधिपद अश्रवणात् तत्फलसम्बन्ध अप्रतीतेश्च प्रकरणेन इष्टकचिदाग्न्युपस्थापितकृत्वङ्गता प्रतीतेश्च विद्यामयकृत्वन्वयो बाध्यते इति पुनः आशंका समीचीनं भोः परन्तु विद्यामयक्रतौ तु विधिः न श्रूयते विधिवाक्यं नास्ति एवं कुर्वीता इति नास्ति परन्तु इष्टकचिदाग्निं चिन्वीता इति विधिः अस्ति चिन्वीता
चयनं कुरुतात् इति विधिवाक्यम्। इष्टगचिदाग्निं चिन्वीत इच्छानुसारम् अग्निचयनं कुर्वीत। तत्र तु विधिवाक्यमस्ति। अत्र मनश्चिदादि वाक्ये विधिवाक्यं नास्ति। यत्र विधिः तत्कृते एव एतदङ्गम्। इष्टगचिदाग्नौ विधिवाक्यमस्ति, तत्र तस्य कृते एव एतदङ्गम् इति चेत् इष्टगचिदाग्निः क्रियामयकृतुः, अतः तत्कृते एव इदमङ्गम् इति चेत् तदानीं एतेषामपि क्रियामयकर्तृङ्गत्वमेव इति कृत्वा क्रियामयत्वमेव मनोमयत्वं नास्ति, विद्यामयत्वं नास्ति, ज्ञानमयत्वं नास्ति इत्यभिप्रायः। विधिरपि तत्कृते एव अस्ति। इष्टकचिदाग्निं चिन्वीता इति। एवं इष्टकचिदाग्नेः एव फलमपि श्रूयते। मनश्चितादीनां कृते पृथक् फल उत्कीर्तनमपि नास्ति। क्रतोः यत्फलं तदेव अङ्गस्यापि, प्रधानस्य यत्फलं तदेव अङ्गस्यापि, इष्टगचिदाग्नेः यत्फलं तदेव अङ्गस्यापि। तर्हि अङ्गकर्म इत्याकारकं प्रधानकर्म विरुद्धं तु न भवति, समानमेव भवेत्। प्रधानकर्म क्रियामयम्, अतः अङ्गकर्मापि मनश्चिदादिकं क्रियामयमेव स्यात् इति पुनरपि प्रबले आक्षेपे सति इष्टगचिदाग्न्युपस्थापितकृत्वङ्गता प्रतीतेः विद्यामयकृत्वन्वयः येषां मनश्चितादीनां विद्यामयकृत्वन्वयः बाध्यते, अपि तु क्रियामयकृत्वन्वयः एव इत्याशङ्क्य आह। श्रुत्यादिबलीयस्त्वाच्च न बाधः। यद्यपि एवं रूपेण चिन्तयितुं शक्यते, परन्तु श्रुतिलिङ्गवाक्यप्रकरणम् इत्येवं रूपेण विद्यमानप्रमाणानां मध्ये श्रुतिरूपस्य प्रबलस्य प्रमाणस्य अत्र विद्यमानत्वात् किमिति श्रुतिः विद्यामय एव इति निर्धारणपूर्वकम् उच्यमाना श्रुतिः। श्रुतिलिङ्गं प्रकरणम् इत्येवं रूपेण विभिन्नानां प्रमाणानाम् अर्थदर्शनात् श्रुत्यादेः प्रकरणात् बलीयस्त्वेन श्रुतिः प्रकरणादिभ्यः बलीयम्। यद्यपि प्रकरणात् ज्ञायते किमिति कृत्वङ्गत्वमेव क्रियामयत्वमेव इति, परन्तु प्रकरणापेक्षया श्रुतिः बलीया। श्रुतिलिङ्गवाक्यप्रकरणं पूर्वं बलीयं। श्रुतिः सर्वथा प्रबलम्। लिङ्गमपि अस्ति तत्र एव इति एवकारः निर्धारणत्वम्। अतः पूर्वतनस्य प्रबलप्रमाणस्य तत्र विद्यमानत्वात् कथं श्रुतिस्तावत् देहैते विद्याचित एव निर्धारणपूर्वकम् उपपादनं तां विवृणोति। विद्याचित एव इत्यस्य निर्धारणवाक्यस्य विवरणमपि करोति इति ज्ञायते। यतोहि मनश्चितः, प्राणचितः, वाक्चितः, चक्षुश्चितः। चक्षुषा चीयते, मनसा चीयते, वाचा चीयते। अग्निः अत्र क्रियया उत्पद्यमानः न भवति, मनसा उपकल्पितो भवति। तस्य व्याख्यानं करोति श्रुतिरेव स्पष्टरूपेण। विद्यया हैवैते एवं विधश्चित्
चिता भवन्ति विद्यया एव एवं विधः मनश्चित् प्राणचित् वाक्चित् चक्षुश्चित् इत्यादयः चिताः भवन्ति उद्दीपिताः भवन्ति नाम अनुचिन्तिताः भवन्ति उपासिताः अनुसन्धीयमानाः भवन्ति इत्यर्थः विद्यया एव चिता भवन्ति ज्ञानेनैव चिता भवन्ति ज्ञानेनैव उपकल्पिताः भवन्ति ज्ञानेनैव अनुसंहिताः कृतानुसन्धानाः भवन्ति लिंगवाक्ये च भाष्ये दर्शिते भाष्ये लिंगवाक्ये च नाम व्याख्यान पुरस्सरं विवरण पुरस्सरं दर्शिते एवं विधः मनः चक्षुरादि व्यापारेषु अग्नित्वं सम्पादयितुः एते मनश्चितादयः विद्यया प्रधानभूतया चिता भवन्ति इत्यर्थः यद्यपि मनः वाक् चक्षुः एतेषाम् अग्नित्वं सम्पादनीयम् नाम अग्निः अग्रे नयतीति अग्निः ज्वालारूपेण अग्निः उपरि नयति खलु तद्वत् मनः चक्षुः चित्तं प्राणः एतेपि येनम् उपासकम् उपरि तदैव नयन्ति तदा यदा च इमानि मनसा उद्दीपितानि भवन्ति ज्वालितानि भवन्ति ऊर्ध्वम् उपरि गम्यमानानि भवन्ति एतेषु मनः चित्तं प्राणः एवं वाक् एतेष्वपि अग्नित्वं सम्पादयितुम् अग्रनयनत्वं सम्पादयितुम् ऊर्ध्वगतित्वम् उपरि गमनत्वं प्रकाशभूयस्त्वं सम्पादयितुम् तत्र इमे मनः प्रभृतयः विद्यया एव चिताः भवन्ति उद्दीपिताः प्रकाशिताः ज्वालिताः उपरि उन्नीताः भवन्ति एतस्मिन्नर्थे एव अत्र उपपादनं करोति अतएव मनसा येषु ग्रहाः मानसैवैषु ग्रहाः मानसैवयेषु मनसा एव येषु ग्रहाः पात्राः गृह्यन्ते तेषां कृते तु एकम् आश्रयस्थानमपि अपेक्षितं खलु मनः अग्नि चित्तं प्राणः इत्यादीनां कृते तेषां कृते पात्राः अपि पृथक् पृथक् रूपेण गृह्यन्ते आश्रयस्थानरूपेण गृह्यन्ते इत्यर्थः ग्रहा अगृह्यन्त ग्रहाणां पात्राणां ग्रहणम् अभवत् इति वदति विधिपद अश्रवणात् विद्यामयकृतविधिः न संभवति अत्र कुत्रापि ग्रहाः अगृह्यन्त इत्यस्ति ग्रहाणां ग्रहणं कुर्वीत इत्येवं रूपेण विधिपदं नास्ति विधिपदस्य अश्रवणात् एतेषां पृथग् रूपेण विधिः इत्येवं रूपेण अपि न भवति विधिः कस्याभूत् इष्टकचिदाग्निञ्चिन्वीत इति इष्टकचिदाग्नौ एव विधिः अतः तद्वत् एतेषामपि चयनं कर्तव्यं परन्तु एतेषां चयनं मानसञ्चयनं विद्यया चयनम् इष्टकचिदाग्नेः तु
क्रियामयं चयनम् अग्नेः उत्पादनम् उद्दीपनम् इत्यर्थः इति। मनसैवेषु ग्रहाः अगृह्यन्ता इति अत्र विधिपद अश्रवणात् विद्यामयकृतविधिः न सम्भवति। यदि विद्यामयकृतविधिः नास्ति तर्हि क्रियामयकृतविधिरेव अस्ति। कृतविधिः क्रियामयस्यैव विद्यमानत्वात् मनोरूपेण क्रिया मानसक्रिया अस्ति खलु विद्यामयक्रिया, तद्विषये विधिर्नास्ति। अतः एतेषां तदङ्गत्वमेव खलु वक्तव्यम्। अतः पुनरपि विद्यामयकृत्वङ्गत्वं न भवति, एतेषां क्रियामयकृत्वङ्गत्वमेव भवति। अतः क्रियामयत्वमेव खलु वक्तव्यं पुनः अपि इति पुनरपि तदसम्भवादेव तदन्वयोऽपि न सम्भवति। नाम विद्यामयकृत्वन्वयोऽपि एतेषां न सम्भवति, नाम विधि अन्वयोऽपि न सम्भवति एतेषाम् इति आशङ्कायां सत्याम् अनुबन्धादिभ्यः प्रज्ञान्तरपृथक्त्ववत् अदृष्टश्च दृष्टश्च तदुक्तम्। यज्ञे यज्ञानुबन्धित्वम् एतेषाम् इति कथं ज्ञायते इति चेत् तत्र यज्ञे यदुच्यते ग्रहः शस्त्रं स्तोत्रं तेन एतेपि यज्ञानुबन्धिनः इत्येवं रूपेण ज्ञायते। तदानीम् इष्टगजिदग्निः अस्ति, तत्कृते शस्त्रमपेक्षितं, स्तुतिरस्ति भवति, ग्रहाः भवन्ति। अतः इष्टगजिदग्नेः अनुबन्धित्वेन रूपेण ग्रहः शस्त्रं स्तोत्रं सर्वमपि आगतम्। अतः इष्टगजिदाग्न्यन्वयीक्रतुः क्रियामयक्रतुः सा विधीयते अपि। अतः विधीयमाना क्रतुः। एवञ्च इष्टगजिदाग्निक्रतुः विद्यामयकृत्वपेक्षया भिन्ना। कुतः? इष्टगजिदाग्निक्रतुः क्रियामयक्रतुः, मनश्चिदाग्निः विद्यामयक्रतुः। अतः क्रियामयक्रतु पृथक्त्वम् एतेषां मनश्चितादीनां स्पष्टरूपेण ज्ञायते। कथम् इति चेत् प्रज्ञान्तरपृथक्त्ववत् यथा प्रज्ञान्तराणां दहरविद्यादीनां पृथक्त्वहेतुभ्यः पृथक्त्वम्। कथम् इति चेत् दहरविद्या भवति, दहरोऽस्मिन् अन्तरा आकाशः तस्मिन् यदन्तः तदुपासितव्यम् इत्येवं रूपेण स्पष्टरूपेण उपासनप्रक्रिया उच्यते। तत्र दहरविद्या प्रज्ञारूपा एव, ज्ञानरूपा एव। अतः दहरविद्यादीनां, दहरविद्या उपकोसलविद्या इत्यादीनां सर्वासां विद्यानां प्रज्ञान्तराणां यथा पृथक्त्वं क्रतुमयक्रिया विद्यापेक्षया पृथक्त्वम् उच्यते, तद्वत् एतस्यापि क्रियामयत्वपेक्षया भिन्नत्वम् इत्येवं रूपेण ज्ञायते। भिन्नमेव इदं। कुतः? तत्र क्रियामयत्वमस्ति, अत्र क्रियामयत्वं नास्ति। यथा दहरविद्यायां क्रियामयत्वं नास्ति, अतएव दहरविद्या पूर्वकाण्डे उक्त क्रियामय विद्याः याः वर्तन्ते ताभ्यः विद्याभ्यः भिन्ना एव भवति।
कस्या भिन्ना दहरविद्या? तद् अग्निहोत्रादिविद्याः वर्तन्ते तत्र अग्निहोत्रादिकं सर्वमपि क्रियामयमेव खलु पूर्वकाण्डे उच्यमानं सर्वमपि क्रियामयमेव तत्सर्वम् अग्निरूपमेव तत्सर्वम् तत्र उपासना नास्ति क्रियामयत्वमेव भवति अत्र तु दहनविद्यायां प्रज्ञा एव विद्यया एव चिन्तनं मनसा एव चिन्तनं मानसिकी वृत्तिः एव पूर्णरूपेण विद्यामयत्वमेव ज्ञानमयत्वमेव दहरादीनां यथा दहरादीनां विद्यामयत्वं तथा मनश्चितादीनामपि विद्यामयत्वमेव कुतः तदस्ति खलु इष्टकचिदाग्निः तदग्नि अपेक्षया एतेषां भिन्नरूपेण कीर्तनात् यावान् तावान् असौ इत्येवं रूपेण यस्य यावत् तथा एतस्यापि इत्येवं रूपेण उच्यते इति चेत् तस्मात् एतेषां भेदः एव ज्ञायते खलु नाम इष्टकचिदाग्नि अपेक्षया मनश्चितादीनां भेदः भिन्नता कुतः एतेषां प्रज्ञारूपत्वं तस्य तु मन इष्टकचिदाग्नेः क्रियारूपत्वम् अतः भेदः गृह्यते यदा दहनविद्यादीनां प्रज्ञान्तराणां प्रज्ञामयत्वात् विद्यानां भेदः गृह्यते क्रतुमयक्रियापेक्षया विद्यापेक्षया अस्माकं तु उभयं शास्त्रम् एकशास्त्रमेव खलु तत्रापि ब्रह्मैव उपास्यम् अत्रापि ब्रह्मैव उपास्यम् तत्र क्रियामयः ब्रह्म क्रियामयं ब्रह्म उपास्यम् अत्र तु ज्ञानमयं ब्रह्म उपास्यम् विद्यामयम् तत्र क्रियाकाण्डे कर्मकाण्डे कर्मणा परमपुरुषः आराध्यः अत्र तु विद्यया परमपुरुषः आराध्यः उपासनम् उभयत्रापि परब्रह्म तत्त्वस्यैव विद्यया उपासनम् अत्र विद्यया उपासनं तत्र कर्मणा उपासनम् अतः प्रज्ञारूपेण विद्यमानं यद्वर्तते विद्यामयकृत्वादिकं विद्यामयम् उपासनादिकं तत्सर्वमपि कर्मकाण्डोदित क्रियामय क्रतुः यदस्ति उपासनं यदस्ति तादृश क्रियामय उपासनापेक्षया एतेषां भेदः स्पष्टः एव अतः एतेषां भेदादिकम् उपपादनीयमित्येव नास्ति ज्ञायते एव स्पष्टरूपेण यदा दहरादिविद्यासु प्रज्ञान्तराणां भेदः दृश्यते तद्वत् अत्रापि इष्टकचिदाग्नि अपेक्षया मनश्चिदादीनां प्रज्ञारूपेण विद्यमानानां भेदः दृश्यते एव अवगम्यते एव स्फुटरूपेण ज्ञायते एव तदेव अत्र उपपाद्य अत एव भेदः उपपाद्यते यावान् तावान् एतेषामिति तावान् इष्टकचिदाग्नेः तावान् मनश्चिदादीनां यद्यत् मनश्चिदादीनां भेदस्य विद्यमानत्वादेव खलु उच्यते तस्य तावान् यावान् एतेषामपि तावान् इत्येवं रूपेण तेषाम् एतेषाम् इति कथनेनैव भेदः स्पष्टरूपेण अवगतो भवति कोऽयं भेदः यत् सः विद्यामयकृतुः एते तु सः क्रियामयकृतुः एते तु विद्यामयकृतवः मनश्चितादयः अतः स्पष्टयन्ति पृथक्त्वहेतुभ्यः दहनविद्यादीनां पृथक्त्वहेतुभ्यः पृथक्त्वम् आदिशब्दात् पूर्वोक्तश्रुत्यादिभ्यः एव गृह्यन्ते एवमेव अत्रापि श्रुतिः लिङ्गम् इत्यादि प्रमाणेभ्यः एव एतेषां मनश्चितादीनां पृथक्त्वं कस्मात् पृथक्त्वम् अग्निचित् अस्ति खलु इष्टकचिदाग्नि अपेक्षया भिन्नत्वम् श्रुत्यादिना अनुबन्धैश्च विद्यामयकृतविधिः परिकल्प्यते इत्यर्थः दृष्टश्च अनुवादस्वरूपेऽपि कल्प्यमानो विधिः अनुवादस्वरूपेऽपि कल्प्यमानो विधिः नाम
यत्र उपासनं मिथ्याकारकं भवति तत् ज्ञानेनैव अनुसन्धीयमानं भवति। क्रियामयक्रतौ अपि विद्यायाः एव प्राधान्यं। क्रियामयक्रतौ अग्निहोत्रादिष्वपि विद्यायाः एव प्राधान्यं, ज्ञानस्यैव प्राधान्यम्। अतएव वदन्ति यदेव विद्यया करोति तदेव वीर्यवत्तरं भवति। यत् ज्ञानेन अवगत्य स्पष्टरूपेण इदमित्थन्तेन रूपेण अवगत्य अनुसन्धानपुरस्सरं विद्यया उपासनेन सतत अनुसन्धानेन करोति तदेव वीर्यवत्तरं भवति इति चेत् क्रतौ क्रियामय क्रतौ अपि ज्ञानस्यैव प्राधान्यम् इति चेत् एतत्तु स्पष्टरूपेण मनश्चिदादिकं तु ज्ञानरूपमेव। अतः एतेषां तु क्रियामयकृत्वपेक्षया भेदः इत्याकारकः स्फुटरूपेण अवगतः एव भवति। अतः एतेषां विद्यामयत्वमेव विद्यामयकृत्वङ्गत्वमेव क्रियामयकृत्वङ्गत्वं नास्ति। दृष्टश्च अनुवादस्वरूपेऽपि यदेव विद्यया करोति इति इत्यादौ तदुक्तं किमिति वचनानि तु अपूर्ववत् वचनानि तु अपूर्वत्वात् इति पूर्वमीमांसासु यदुक्तम् अतिदेशाच्च इष्टकचित शेषभूतकृत्वन्वयो गम्यते। इष्टकचिदग्निः यदस्ति तत्कृते एव शेषभूतत्वेन रूपेण कृत्वन्वयो गम्यते इति यदुक्तं तद्विषये पुनः प्रत्युत्तरं यच्छति। शेषीभूतकृत्वन्वय इष्टकचित् अग्निः तदेव शेषीभूतं। शेषः इमे के मनश्चितादयः। अतः तदन्वयः एव खलु भवति। तच्छेषी अङ्गिनः अङ्गी भवति चेत् तस्य कृते एतद् अङ्गम् इति चेत् अङ्गी क्रियामयं चेत् अङ्गमपि क्रियामयमेव स्यात्। अङ्गिनः यत् स्वरूपं तदेव अङ्गस्यापि इति खलु भवेत्। अतः क्रियामयत्वमेव एतेषाम् इत्येवं रूपेण यत् पूर्वम् अपि पूर्वपक्षिभिः उक्तं तत्कृते पुनः उपपादनं करोति। न सामान्यादप्युपलब्धेः मृत्युवत् न हि लोकापत्तिः न अवश्यम् अतिदेशेन तुल्यदेशत्वमपि आश्रयणीयम्। एतेषां मनश्चितादीनाम् अग्निचित् समानत्वं न आश्रयणीयम्। न सामान्यात् इष्टकचिदाग्नितुल्यत्वम् इष्टकचित् अग्निरूपम् अतः तत्तुल्यत्वं तत्समानत्वम् एतेषां मनश्चितादीनां न आश्रयणीयम्। अतिदेशेनापि न आश्रयणीयम्। येन केनचित् सामान्येन अतिदेशोपलब्धेः नाम तदपि चित् एतदपि चित् अग्निचित् एवञ्च मनश्चित् नाम उद्दीपनम् उभयेषु समानता वर्तते। अग्नौ अपि उद्दीपनं वर्तते, ऊर्ध्वगतिः अस्ति। मनः इत्यादिष्वपि चित्त्वं नाम चैतन्यं प्रकाशमयत्वम् ऊर्ध्वगामित्वं वर्तते इति कृत्वा उभयोः सामान्यता समानरूपता वर्तते इति कृत्वा तेनापि एतेषाम् अतिदेशत्वं न उपलभ्यते। केनचित् सामान्येन अतिदेशोपलब्धेः समानधर्मेण एतदुभयमपि समानम् इत्येवं रूपेण किमपि प्रमाणादिकं यद्यपि उपलभ्यते। अतः स एष एव मृत्युः य एष एतस्मिन् मण्डले पुरुषः इतिवत् फलसामान्येन भविष्यति अतिदेशः।
स एष एव मृत्युः य एष एतस्मिन् मण्डले पुरुषः नाम एतस्मिन् मण्डले यः पुरुषः भवति सः एष एव मृत्युस्वरूपः भवति इति मृत्युलोकापत्तिः तत्र अतिदृश्यते मृत्युलोकापत्तिः इति चेत् कोऽर्थः मृत्युवत् संहर्तृत्वम् एतस्य इत्यर्थः यः अत्रैव एवं रूपेणैव निपतति नाम एतेषां कर्तुमय सामान्य धर्मेण स्वीकृत्य एतेषामपि कर्तुमयत्वमेव क्रियामयत्वमेव इत्येवं रूपेण अवगत्य एतस्मिन् संकुले एव निपतति तदानीं तत्कृते मृत्युवत् संहर्तृत्वमेव नाम सः विनष्टो भवति इत्यर्थः नाशं प्राप्नोति इति पुनरपि तत्र उपपादनात् तत्र इष्टकचिदाग्नि शेषीभूतत्वरूपेण अस्य अन्वयः न वक्तव्यम् नाम कृत्वन्वयः एव एतेषाम् इत्येवं रूपेण अग्निरूपेण अन्वयः एव एतेषामपि इत्येवं रूपेण क्रियामयत्वं न हि अन्वेतव्यम् इत्यभिप्रायः अपि तु विद्यामयत्वमेव पुनरपि वदति तत्र परेण च शब्दस्य ताद्विध्यम् परेण च ब्राह्मणेन अस्य मनश्चिदाद्यभिधीयमानः शब्दस्य ताद्विध्यं तद्विधस्य भावः ताद्विध्यम् इति चेत् तद्विधत्वम् इत्यर्थः तस्य यः विधः तदेव अस्य तद्विधत्वं मनश्चितः यद्वर्तते तद्विधत्वं मनश्चिदि समानत्वम् इत्यर्थः ताद्विध्यं मनश्चिद्वत्वम् इत्यर्थः मनश्चिदि किम् शब्दः उच्यते किमिति विद्यामय प्रतिपादकत्वम् अवगम्यते मनश्चितः अपि नाम अग्नि विद्यामयत्वम् अवगम्यते कथं परेण हि ब्राह्मणेन अयं वावलोकः एषोऽग्निचितः तस्याप एव इत्यादिना पृथक्फला विद्यैव विधीयते अग्निरहस्ये क्रियामया एव विधीयन्ते इति नास्ति नियमः इत्यर्थः अयं वावलोकः एषः अग्निचितः तस्याप एव अयं वावलोकः एषोऽग्निचितः अग्निचित् यद्वर्तते तत्कृते अयं वावलोकः इत्येवं रूपेण अयम् अग्निलोकः एव इत्येवं रूपेण तत्कृते फलस्य उत्कीर्तनं वर्तते अग्निचितः एतत् फलमिति चेत् तस्य कृते एतदेव फलमिति तु नास्ति तत्कृते तु विद्या नाम पृथक् फला विद्यैव विधीयते अग्निचित् यदस्ति तत्कृते एतत् फलं तद्भिन्नस्य कृते फलस्य विधानं नास्ति नाम मनश्चितादीनां तु एतत् फलं न भवति इत्यर्थः अतः एतत् किं प्रकरणम् अग्निरहस्यं तो अग्निरहस्ये क्रियामयः एव विधीयन्ते इत्येवं रूपेण निर्णयो भवति अग्निरहस्यम् अतः अत्र क्रियामयत्वमेव उच्यते इत्येवं रूपेण नियमो नास्ति क्रियामयत्वमेव वक्तव्यम् इत्येवं रूपेण नियमो नास्ति यद्यपि अग्निविद्या तत्र मनश्चिदाग्निः अपि अस्ति मनश्चिदाग्निः क्षम्यतां तत्र किमस्ति इष्टकचिदाग्निः अस्ति इष्टकचिदाग्निं चिन्वीत इत्येवं रूपेण तस्य चयनविधिः अपि अस्ति
अतः तत्र विद्यामय अग्न्यादिकं न निरूपणीयमिति तु नास्ति क्रियामयत्वमेव इत्येवं रूपेण नियमो न भवति तत्रैव विद्यामयरूपेण उपकल्पनस्य मनश्चिदादीनाम् उपपादनात् अतः क्रियामयाः एव अग्निरहस्ये विधीयन्ते इति नियमः न नाम विद्यामयाः अपि अग्निरहस्ये विधातुम् अर्हन्ति इत्यभिप्रायः अग्निरहस्यम् इष्टकचिदाग्निः विहितः अतः तस्य अङ्गरूपेण एतेषां विधानं क्रियते विहितानाम् एतेषां क्रियामयत्वमेव इति नियमो नास्ति खलु विद्यामयाः एव एते इत्येवं रूपेण स्पष्टरूपेण अवधारणमपि दृश्यते क्रियामया एव विधीयन्ते इति नास्ति नियमः क्रियाप्रकरणे तु अनुबन्धरूपेण मनश्चिदादीनां सम्पादनीयानाम् अग्न्यङ्गानां भूयस्त्वात् क्रियते अग्नेः अङ्गरूपेण मनसा चीयमानानाम् एतेषां मनश्चिदादीनाम् अनुबन्धः तत्र दृश्यते तदनुसृत्य बन्धः किम् अनुसृत्य इष्टकचिदग्निम् अनुसृत्य एते बध्यन्ते उपपाद्यन्ते अनुबध्यन्ते मनश्चिदादयः इत्यर्थः अग्न्यङ्गानां भूयस्त्वात् क्रियते अतः विद्यामयकृत्वङ्गभूता एव मनश्चिदादयः अतः मनश्चिदादयः मनश्चित् प्राणचित् वाक्चित् चक्षुश्चित् इत्येवं रूपेण विद्यमानानाम् एतेषां क्रियामयकृत्वङ्गभूतत्वमेव न तु विद्यामयकृत्वङ्गभूतत्वम् विद्यामयकृत्वङ्गभूतत्वमेव न तु क्रियामयकृत्वङ्गभूतत्वम् इत्यर्थः क्रियामयत्वं नास्ति एतेषां विद्यामयत्वमेव इत्यभिप्रायः इति अतः क्रियामयक्रतु मध्ये विहितस्यापि एतस्य विद्यामयकृत्वङ्गभूतत्वेन रूपेणैव ग्रहणं कर्तव्यं मनश्चिदादीनाम् अग्निरहस्ये प्रोक्तानाम् इष्टकचिदाग्नि अङ्गत्वेन रूपेण उपपादितानामपि एतेषाम् इत्यभिप्रायः इति पूर्वविकल्पः प्रकरणात् स्यात् क्रियामानसवत् अतिदेशाच्च विद्यैव तु निर्धारणात् दर्शनाच्च श्रुत्यादिबलीयस्त्वाच्च न बाधः अनुबन्धादिभ्यः प्रज्ञान्तरपृथक्त्वदृष्टश्च तदुक्तम् न सामान्यादप्युपलब्धेर्मृत्युवन्न हि लोकापत्तिः परेण च शब्दस्य ताद्विध्यं भूयस्त्वानुबन्धः भूयस्त्वात्वनुबन्धः इति सप्तसूत्रात्मकम् इदं पूर्वविकल्पाधिकरणं सम्पूर्णम् श्रीमते रामानुजाय नमः ரெண்டு மூணு வாட்டி பாரோம் நல்லா மனசுக்கு வரல காப்பரேட் பண்ணா இதை நீ திரும்பி